ఓం నమో వెంకటేశాయ అందరికీ నమస్కారం ఈరోజు వీడియో శ్రీ ఆదిశంకరాచార్య స్వామి విరచితం శ్రీ దక్షిణామూర్తి వర్ణమాల స్తోత్రము మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోనట్లయితే ప్లీజ్ సబ్స్క్రైబ్ శ్రీ ఆదిశంకరులు దక్షిణామూర్తిపై చాలా స్తోత్రములు రచించారు అందులో శ్రీ దక్షిణామూర్తి చతుర్వింశతి వర్ణమాల స్తోత్రం ఒకటి వర్ణమాల స్తోత్రం అంటే శ్రీ దక్షిణామూర్తి మంత్రం గాయత్రి మంత్రం వలె ఇరవై నాలుగు అక్షరాలతో కూడుకున్నది శ్రీ దక్షిణామూర్తి నామాన్ని నిత్యం మననం చేసుకుంటే అదే మంత్రం అవుతుంది ఆ మంత్రశక్తిని అందరికీ అందజేయడానికి శ్రీ ఆదిశంకరులు ఆ మంత్రంలోని ఒక్కొక్క అక్షరంతో ఒక్కొక్క శ్లోకాన్ని రచించారు మొత్తం ఇరవై నాలుగు అక్షరాలతో ఇరవై నాలుగు శ్లోకములు అందించారు ఈ శ్లోకములు శుచిగా స్వామికి నమస్కారం చేసుకుని నిత్యానుష్ఠానంగా చేయవచ్చు ఇది మంత్ర గర్భితంగా సమకూర్చారు ఈ స్తోత్రం నందలి ప్రతి శ్లోకంలోని అక్షరములు వరుసగా చేర్చించో ఓం నమో భగవతే దక్షిణామూర్తయే మేధాం భూర్త స్వాహ అను దక్షిణామూర్తి మహామంత్రమగును దక్షిణామూర్తిని ఆరాధించిన వారికి కష్టాలు తొలగిపోయి విద్య ఆరోగ్యం గురుబలం సంపదకు కొదవ ఉండదు यद्भासेदं भाति समस्तं वियदादि यस्याज्ञातस्वस्वपदस्थाविधिमुख्या तं प्रत्यं चं कलयामि तं प्रत्यं दक्षिणवक्त्रं कलयामि नम्राङ्गाणां भक्तिमतां यः पुरुषाद्धान् धिप्रं हन्ति च तत्सर्वविपत्तिः पादाम्भोजाधस्तनितापस्मृतिमीशम् तं प्रत्यञ्चं दक्षिणवक्तं कलयामि तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मोहध्वस्तै वैनिकवैयासिखि मुख्याः संविन्मुद्रा पुस्तकवीणाक्षगुणान्यम् हस्ताम्भोजैर्बिभ्रतमाराधितवन्तः तं प्रत्यञ्चं चं दक्षिणवक्त्रं कलयामि तं प्रत्यञ्चं चं दक्षिणवक्त्रं कलयामि भद्रारूढं भद्रदमाराधयितॄणां भक्तिश्रद्धा प्रणमन्ति आदित्यायं वाञ्छितसिद्धि करुणाब्धिं तं प्रत्यं चं दक्षिणवक्त्रं कलयामि तं प्रत्यं चं दक्षिणवक्त्रं कलयामि गद्भान्तस्ता प्राणिनयेते भवपाश्छेदे दक्ष्यं निश्चितवन्तः शरणम्यम् आराध्याङ्घ्रिप्रस्फुरदम्भोरुहयुग्मम् तं प्रत्यं दक्षिणवक्त्रं कलयामि धन्याः संस्कृतिवादेरतिमात्राद्भीताः सन्तः पूर्णस्य से शाङ्कद्युतियस्य सेवन्ते ध्यासीनमनं तं वटमूलम् तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तं प्रत्यं चं दक्षिणवक्त्रं कलयामि तेजस्तोमै रङ्गदसङ्घट्टितभास्वन्माणि क्योथैर्भासितविश्वोरुचिरैर्यः तेजोमूर्तिं खानिलतेजःप्रमुखाब्धिम् तं प्रत्यं दक्षिणवत्रं कलयामि तं प्रत्यं दक्षिणवत्रं कलयामि दध्याज्यादिद्रव्यकककर्माणि त्यक्त्वा काङ्क्षां कर्मफलेष्वत्र करोति यज्जिज्ञासां रूपफलाधीक्षिति देवः स तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तं प्रत्यञ्चं दक्षिणवक्त्रं कलया क्षिप्रं लोकेयं भजमानः पृथुपुण्यः प्रध्वस्तादिः प्रोर्जितसंसृत्यखिलातिः प्रत्यभूतं ब्रह्मपरं संरमते यः तं प्रत्यं चं कलयामि तं प्रत्यं चं कलयामि ेत्येवं यन्मनुमध्यस्थितवर्णान् भक्ताः काले वर्णगृही चैप्रजपन्तः मोदं ते सम्प्राप्तसमस्तश्रुतिसन्त्राः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तं प्रत्यं चं दक्षिणवक्त्रं कलयामि मूर्तिश्चाया निर्जितमन्दाकिनी कुन्दप्रालेयाम्भोरासि सुधा भूतिसुरेभा यस्याभ्राभाः सविधौ दक्षिरोधिः क्त्रं कलयामि तप्तस्वर्णच्छायजटाजूटकटाः प्रोद्यद्वीचिवल्लिविराजत्सुरसिन्धुम् नित्यं सूक्ष्मं नित्यनिरस्ताखिलदोषम् तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तं प्रत्यञ्चं चं दक्षिणवक्त्रं कलयामेन ज्ञातेनैव समस्त विदितम् ्याद्यस्मादन्यद्वस्तु जगत्यां सश्रृङ्गम् यं प्राप्तानां नास्ति परं प्राप्यमनादिं तं प्रत्यं दक्षिणवक्त्रं कलयामि तं प्रत्यं दक्षिणवक्त्रं कलयामि मत्तो मारो यस्य ललाटाक्षी भवाग्निस्पूर्जत्कील प्रोषितभस्मीकृतदेहः तद्भस्मासीद्यस्य सुजातः पटवा तं प्रत्यं चं दक्षिणवक्त्रं कलयामि तम् प्रत्यञ्चम् दक्षिणवक्त्रम् कलय ह्यम्भोराशौ संस्कृतिरूपे लुठताम् तत्पारं गन्तुं यत्पदभक्तिदृढनौका सर्वाराध्यं सर्वगमानन्दपयोनिधिम् तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तं प्रत्यञ्चं चं दक्षिणवक्त्रं कलयामि मेधावी स्यादिन्दुवतं संधृतवीणं कर्पूराभं पुस्तकहस्तं कमलाक्षम् ते ध्यायन्यस्य वपुर्धां निमिषाधं तं प्रत्यं दक्षिणवक्त्रं कलयामि तं प्रत्यं दक्षिणवक्त्रं कलयामि धाम्नां धाम, धाम प्रौढरुचीनां परमम् यत् यत्सूर्यादीनां यस्य स हेतुर्जगदादेः एतावाण्यो यस्य न सर्वेश्वरमेध्यं तं प्रत्यं चं दक्षिणवक्त्रं कलयामि तं प्रत्यं चं दक्षिणवक्त्रं कलयामि प्रत्याहार णनिरोधाधि समर्थैर्भक्तैर्धान्तैः संयतचित्तैर्यतमानैः स्वात्मत्वेन ज्ञायत एव त्वरयायः तं प्रत्यं दक्षिणवक्त्रं कलयामि तं प्रत्यं चं ज्ञांसि भूतान् प्राणिन एतान् फलदाता चित्तान्तस्थः प्रेरयति स्वे सकलेद्भिकृत्ये देवः प्राक्तनकर्मानुसरसंसह तं प्रत्यं चं दक्षिणवत् वक्त्रं कलयामि तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि प्रज्ञामात्रं प्रापितसं विन्निजभक्तम् प्राणाक्षादेः प्रेरयितारं प्रणवाधम् प्राहुः प्राज्ञाविदितानुस्रवतत्वा सह तं प्रत्यचं दक्षिणवक्त्रं कलयामि तं प्रत्यं दक्षिणवक्त्रं कलयामि यस्यां ज्ञानादेवनृणां संस्कृति बोधो यस्य ज्ञानादेव विमोक्षो भवतीति स्पष्टं भ्रूते वेदशिरोदेशिकमाद्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि छन्ने ज्विद्यारूपपटेनैव च विश्वम् यत्राध्यस्तं जीवपरेशत्वमपीदं भानोर्भानुष्वम्बुवदस्ताखिलभेदं तं प्रत्यं कलयामि तं प्रत्यं चं दक्षिणवक्त्रं कलयामि स्वापस्वप्नौ। जाग्रदवस्तापिनयत्र। जाग्रदवस्थापि न यत्र प्राणश्वेतः सर्वगतो यः कूटस्थो यः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तं प्रत्यं चं दक्षिणवक्त्रं कलय हाहेत्येवं विस्मय मीयुर्मुनिमुख्याज्ञाते यस्मिन् स्वात्मतयानात्मविमोहः नात्मविमोहः प्रत्यग्भूते ब्रह्मणि यातः कथमित्थं तं प्रत्यं चं दक्षिणवक्त्र वक्त्रं कलयामि तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि यैषारम्यैर्मयूराभिधवृत्तैरादौ कृता यन्मनुवर्णैर्मुनिभङ्गीतामेवैतां दक्षिणवक्त्रकृपया सा

సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు